ऋणमोचन मङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भूमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः दुरुष्टे कर्ता प्रहर्ता च सर्वकाम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धरणि विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येत् पठनीयं सदा नृभिः न तेषाम्भोमजा पीड स्वल्पापि भवति क्वचित् अङ्गारकं महाभाग भगवन्भक्तवत्सल त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयापमृत्यवः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्त्रा दुराराढ्या भोगमुक्ता जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तक्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्येन ग्रहराजो महाबलः पुत्रां देहि धनं देहि मस्मि शरणं गतः ऋण दारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो दनदो युवा इति श्री सम्पूर्णम् ॐ ऋणमोचन मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भूमौ पूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः दुरुष्टे कर्ता प्रहर्ता च फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धरणि विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकैष्येत् पठनीयं सदा नृभिः न तेषाम्भो मजा पीड स्वल्पापि भवति क्वचित् अङ्गारकं महाभाग भगवन्भक्तवत्सल त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये यः भयक्लेशमनस्ताप नश्यन्तो मम सर्वदा अतिवक्त्रा दुराराध्य भोगमुक्ता जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तुका कथा तेन त्वं सर्वसत्येन ग्रहराजो महाबलः पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋण दारिद्र्यदुःखेन ना शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतिं श्रियमाप्नोति अपरो दनदो युवा इति श्री सम्पूर्णम् ॐ ऋणमोचन मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भूमो पूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः दुरुष्टे कर्ता प्रहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धरणि गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकयिष्येत् पठनीयं सदा निर्विहि न तेषाम्भोमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकं महाभाग भगवन्भक्तवत्सल त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये यः भयक्लेशमनस्ताप नश्यन्तो मम सर्वदा अतिवक्त्रा दुराराध्य भोगमुक्ता जितात्मनः तुष्टो ददासि साम्राज्यं मृष्टो हरसि तत् क्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्येन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्रदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतम् महतिं श्रियमाप्नोति अपरो दनदो युव इति श्री ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम् ॐ ऋणमोचनमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमौ पूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः दुरुष्टे कर्ता प्रहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धरणिगर्वसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकयिष्येत् पठनीयं सदा नृभिः न तेषाम्भोमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भक्तवत्सला त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्ये यः भयक्लेशमनस्तापा नश्यन्तो मम सर्वदा अतिवक्त्रा दुराराध्य भोगमुक्ता जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तु कथा तेन त्वं सर्वसत्येन ग्रहराजो महाबलः पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्रदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौती च धरासुतम् महतिं श्रियमाप्नोति अपरो दनदो युवा इति श्री ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम् ॐ ऋणमोचनमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋण धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमौ भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः दुरुष्टे कर्ता प्रहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रम् अवाप्नुयात् धरणिगर्वसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकैश्चेत् पठनीयं सदा नृभिः न तेषाम्भोमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भक्तवत्सला त्वां नमामि ममाशेष मृणमाशो विनाशय ऋणरोगादिदारिद्र्यं ये चान्येयापमृत्यवः भयक्लेशमनस्ताप नश्यन्तो मम सर्वदा अतिवक्त्रा दुराराध्य भोगमुक्ता जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तक्षणात् विरिञ्च शक्रविष्णूनां मनुष्याणां तु तुका तेन त्वं सर्वसत्येन ग्रहराजो महाबलः पुत्रां देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्रदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौती च धरासुतम् महतिं श्रियमाप्नोति अपरो दनदो युवा इति श्री सम्पूर्णम्